शरणं परमेश्वर। भस्मं समर्पयामि। अक्षतां चावल चढ़ाएं। ओम अक्षतश्च श्रेष्ठा बहुमाता यशोभिता मया निवेदिता भक्त्या गृहाणां परमेश्वर। पुष्पं पुष्पमालां। ॐ ओषधिः प्रतिमोदत्वं भुजवते प्रसोवरे अश्वाइव सयत्वरिर्विरुदः पारविष्णवः। बिल्वपत्राणि वा। ॐ नमो बिल्विने जगमिने च नमो भरुमिने च मरुतिने च नमः श्रुताय च श्रुतसेनाय च नमो द्वन्द्व्याय च अनन्याय च। ॐ त्रिदलं त्रिगुणाधारं त्रिनेत्रं त्रिधायुधं श्रीगणमपापसंहारं बिल्वपत्रं शिवार्पणम्। ॐ बिल्वपत्राणि सुपुष्पाणि महेश्वर। सुगन्धिने भवाने च शिव त्वां कुसुमप्रिया। ॐ त्रिशाखे बिल्वपत्रे च अशिद्रे कोमलेषु मे। पूजां करिष्यामि गृहाणां परमेश्वर। ॐ श्रीवृक्षामृतसम्भूतं शङ्करस्य सदा प्रियम्। पवित्रं ते प्रयच्छामि बिल्वपत्रं सुरेश्वर। ॐ त्रिशाखे बिल्वपत्रे च अशिद्रे कोमलेषु मे। तां पूजयामि विश्वेश प्रसन्नो भव सर्वदा। ॐ अमृतोद्भव श्रीवृक्षं शङ्करस्य सदा प्रियम्। तत्ते शम्भो प्रयच्छामि बिल्वपत्रं सुरेश्वर। ॐ भगवती भवानी शङ्कराय बिल्वपत्राणि समर्पयामि। दुर्वाङ्कुरान् दुर्वा चढ़ाएं। ॐ काण्डात् काण्डाध्वरो हन्मे भर्गः भर्गध्वरे बाणो दुर्गे प्रतनो सहस्रेण शतेन च। सिन्दूरं सिन्दूर चढ़ाएं। ॐ सिन्दूरिव ध्वने योगनादो वात प्रमृयः पतयन्निरवाः घृतस्य धारा अर्को न वाजी गायताविन्दन्नोर्विवेः बिन्वमानः। सुगन्धि द्रव्यम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। अतः अंग पूजा। अपने अपने बाएं हाथ के ऊपर चावल फूल ले या पूजयामि बोलेंगे, थोड़ा थोड़ा चढ़ाते जाए। ॐ ईशानाय नमः। पादौ पूजयामि। ॐ शङ्कराय नमः। जङ्घे पूजयामि। ॐ शूलपाणये नमः। गुल्फयो पूजयामि। ॐ शम्भवे नमः। कटिं पूजयामि। ॐ श्याशम्भवे नमः। गुह्यं पूजयामि। ॐ महादेवाय नमः। नाभिं पूजयामि। ॐ विश्वकर्तरे नमः। उदरं पूजयामि। ॐ सर्वतोमुखाय नमः। पार्श्वे पूजयामि। ॐ स्थाणवे नमः। स्तनौ पूजयामि। ॐ नीलकण्ठाय नमः। कण्ठं पूजयामि। ॐ शिवात्मने नमः। मुखं पूजयामि। ॐ त्रिनेत्राय नमः। नेत्रे पूजयामि। ॐ नागभूषणाय नमः। शिरः पूजयामि। ॐ देवादिदेवाय नमः। सर्वाङ्गं पूजयामि। ॐ अघोराय नमः। ॐ पशुपतये नमः। ॐ शिवाय नमः। ॐ विरूपाक्षाय नमः। ॐ विश्वरूपाय नमः। ॐ त्र्यम्बकाय नमः। ॐ भैरवाय नमः। ॐ कपर्दिने नमः। ॐ शूलपाणये नमः। ॐ ईशानाय नमः। ॐ महेश्वराय नमः। ॐ उमाये नमः। ॐ शङ्करप्रियाय नमः। ॐ पार्वत्यै नमः। ॐ गौरजे नमः। ॐ काल्ये नमः। ॐ कालिन्द्रिये नमः। ॐ कौटर्ये नमः। ॐ विश्वदारिण्ये नमः। ॐ हन्त्रां नमः। ॐ हन्त्रे नमः। ॐ गङ्गादिव्ये नमः। ॐ भवाक्षिरिमूर्तये नमः। ॐ शर्वाय जलमूर्तये नमः। ॐ रुद्राय अग्निमूर्तये नमः। ॐ उग्राय वायुमूर्तये नमः। ॐ भीमाय आकाशमूर्तये नमः। ॐ पशुपतये यजमानमूर्तये। नमः। ओम महादेवाय सोममूर्तये नमः। ओम ईशानाय सूर्यमूर्तये नमः। ओम अघोराय नमः। ओम पशुपतये नमः। ओम शर्वाय नमः। ओम विरूपाक्षाय नमः। ओम विश्वरूपिणे नमः। ओम त्र्यंबकाय नमः। ओम कपिर्दिने नमः। ओम भैरवाय नमः। ओम शूलपाणये नमः। ओम ईशानाय नमः। ओम महेश्वराय राय नमः। विनियोगः। जल लें अपने अपने हाथ में। ओम श्री शिवाष्टोत्तर शतनाम मंत्रस्य नारायण श्री विष्णु सदाशिवो देवता गौरी उमा शक्ति श्री साम्ब सदा शिव प्रीतये अष्टोत्तर शतनाम शिव पूजने विनियोग विनियोगः। जल छोड़ दी, प्रणाम करी। ओम शांताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं कपिसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रिनयनेन योगिविर्ध्यानगम्यं वन्दे शम्भो भवभयहरं सर्वलोकैकनाथम्। बोलिए शंकर भगवान की जय। भगवान शंकर जी के 108 नाम से विशेष भोजन। जब नमक का उच्चारण हो, थोड़े थोड़े चढ़ाते जाएं, पुष्प चढ़ाते जाएं, बिल्व पत्र है, बिल्व पत्र चढ़ाते जाएं। ओम शिवाय नमः। नमः। ओम शंभवे नमः। ओम पिनाकिने नमः। ओम शशिशेखराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम कपर्दिने नमः। नीललोहिताय नमः। ओम शंकर प्रियाय नमः। ओम शूलपाणये नमः। ओम खट्वाङ्गिने नमः। ओम विष्णुवल्लभाय नमः। ओम शिविविष्टाय नमः। ओम अंबिकानाथाय नमः। ओम श्रीकंठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम त्रिलोकीशाय नमः। ओम श्रीकंठाय नमः। ओम शिवप्रियाय नमः। ओम उग्राय नमः। ओम कपालिने नमः। ओम कौमारये नमः। ओम अंधकासुरसूदनाय नमः। ओम गंगाधराय नमः। उललाटाक्षाय नमः। ओम कालकालाय नमः। ओम कृपानिधये नमः। ओम भीमाय नमः। ओम पार्श्वहस्ताय नमः। ओम मृगपाणये नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम क्वाचिने नमः। ओम कठोराय नमः। ओम त्रिपुरान्तकाय नमः। ओम मृगङ्काय नमः। ओम वृषभारूढाय नमः। भस्मोदुर्विग्रहाय नमः। ओम सामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रिमूर्तये नमः। ओम अश्विनीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मने नमः। ओम सौं सूर्याग्निलोचनाय नमः। ओम हविषे नमः। ओम यज्ञमजाय नमः। ओम पंचवक्त्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणनाथाय नमः। ओम प्रजापतये नमः। ओम हिरण्यरेतसे नमः। ओम दुर्धर्षाय नमः। ओम गिरिशाय नमः। ओम गिरिशाय नमः। ओम अनंताय भुजंगभूषणाय नमः। ओम गर्वाय नमः। ओम गिरिदण्डिने नमः। ओम प्रियाय नमः। ओम अष्टमूर्तये नमः। आत्मने नमः। ओम सात्विक नमः। ओम सुविग्रहाय नमः। ओम शाश्वताय नमः। ओम खण्डपर्शवे नमः। ओम अजाय नमः। ओम बाष्पीमोचकाय नमः। ओम कृतिवाससे नमः। ओम पुरहरातये नमः। ओम भगवते नमः। ओम प्रथमाधिपाय नमः। ओम मृत्युञ्जयाय नमः। ओम सूक्ष्मं तन्भवे नमः। ओम जगद्व्यापिने नमः। ओम जगद्गुरवे नमः। ओम व्योमकेशाय नमः। ओम महासेनाय नमः। ओम जनकाय नमः। ओम चारुक्रमाय नमः। ओम रुद्राय नमः। ओम भूतपतये नमः। ओम स्थानवे नमः। ओम। राजपत्न्याय नमः। ॐ दिगम्बराय नमः। ॐ प्रीडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। महादेवाय नमः। ॐ अभ्यक्ताय नमः। ॐ हरये नमः। पुष्पदन्तविदे नमः। भगनेत्रविदे नमः। अपवर्गप्रदाय नमः। व्यग्रहाय नमः। अव्यक्ताय नमः। ॐ अनन्ताय नमः। रक्षादुर्हराय नमः। ॐ सहस्राक्षाय नमः। ॐ तारकाय नमः। ॐ हराय नमः। ॐ सहस्रपदे नमः। ॐ श्री परमेश्वराय नमः। धूपं दीपं धूप ज्योति करें। ॐ जाते समसे भगवते धनुर्दयात्मान् विश्वदज्ञमया परिभुजा परिधन्वनो हे निरस्मान् वृणुतु विश्वतः अधो यैगति सवारे अस्मिन् देहितं मा। ॐ भगवते साम्ब सदा शिवाय नमः। धूपं ग्रापयामि, दीपं दर्शयामि, हस्तो प्रक्षालयामि। हाथ धोए, अपने अपने नैवेद्य चढ़ाए, भोग लगाए भगवान शंकर बाबा को। ओम जो भी इस चैनल के माध्यम से घर बैठे दर्शन कर रहे हैं, भगवान शंकर जी का, महाराज जी का आशीर्वाद उन सब पे बना रहे। अगर आपके पास समय है, अपना कीमती समय निकाल करके इस यज्ञशाला में, भागवत कथा में और महाराज जी के दर्शनों के लिए जरूर आए, क्योंकि ये सौभाग्य भगवान की कृपा से ही प्राप्त होता है। तो सबसे अनुरोध है, प्रार्थना है कि यदि आपके पास समय है, आप जहाँ आने तक सक्षम है, तो कृपया अपना कीमती समय निकाल करके यज्ञशाला की परिक्रमा करें, यज्ञ नारायण भगवान के दर्शन करें। भगवान शंकर जी का भिन्न भिन्न प्रकार से यहाँ पे विद्वानों द्वारा पूजन किया जा रहा है और महाराज जी के द्वारा यहाँ कथा की जा रही है। बहुत ही सुंदर और भव्य आयोजन महाराज जी के द्वारा किया गया है। सुव्यवस्थित तरीके से जहाँ सुचारू रूप से सारी विधियां संपन्न ब्राह्मणों के द्वारा की जा रही हैं। तो जो भी आने में यहाँ सक्षम है, तो कृपया अपना कीमती समय निकाल करके इस यज्ञ में आए, यज्ञशाला के दर्शन करें, परिक्रमा करें और पुण्य के भागी बने। जय श्री राधे। समर्पयामि ताम्बूलपत्राणि। ॐ विभुरोगेण देवाय वदन् वदा वदन्तो त्यासीदायं ग्रीष्मैद्महाशरतमिः। ताम्बूलपत्राणि समर्पयामि। द्रव्य दक्षिणां दक्षिणा चढ़ाए। ओम हिरण्यगर्भः वर्धताग्रे भूतस्य यातः पतिरेकासीत पृथिवी द्यामुदे मां कस्मै देवाय विगाविदेम। ॐ दक्षिणा स्वर्णसहिता यथाशक्ति समर्पिता अनन्तफलदातेन गृहाणा परमेश्वर। द्रव्यदक्षिणां समर्पयामि। पुष्पोदेकतर्पणा। ॐ भवं देवा तर्पयामि। ॐ सर्वं देवा तर्पयामि। ॐ ईशानं देवा तर्पयामि। ॐ पशुपति देवा तर्पयामि। ॐ रुद्रं देवा तर्पयामि। ॐ भीमं देवा तर्पयामि। ॐ महन्तं देवा तर्पयामि। ॐ देवदेवं तर्पयामि। ॐ श्रेष्ठाय नमः पुनरात्मनीय ज्येष्ठाय नमः मधुपर्कः। मधुपर्क ग्रहणेन सर्वदा मधुपर्कः मधुपर्क प्रधानेन प्रीतो महेश्वरः। ॐ कालाय नमः गन्धः। ॐ कल्विकरणाय नमः पुष्पाणि। ॐ सर्वभूतदमनाय नमः धूपः। ॐ भवोद्भवाय नमः नैवेद्यः। अष्टौ पुष्पाञ्जल्यः। ॐ भवाय देवाय नमः। ॐ शिवाय देवाय नमः। ॐ ईशानाय देवाय नमः। ॐ पशुपतये देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ महते देवाय नमः। ॐ अघोरे घोर घोर। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम प्रणाम करते जाए। ओम सर्वाक्षितिमूर्तये नमः। ओम भवाय जलमूर्तये नमः। ओम रुद्राय अग्निमूर्तये नमः। ओम भीमाय आकाशमूर्तये नमः। ओम पशुपतये यजमानमूर्तये नमः। ओम महादेवाय सोममूर्तये मूर्तये नमः। एवं संपूज्य तथा सहस्र।